पुष्टां करेशनीम् ईश्वरीकं सर्वभूतानां तामिहोपह्वये श्रियं श्रीगन्धोदकस्नानं श्रीवल्ली देवसेन श्री सुब्रह्मण्येश्वर स्वामिने नमो नमः इति गन्धोदकस्नानं समर्पयामि पस्पेंడి కొంచెం हरिद्रञ्चमयानीतं देवी कल्याणदायिनी शोभाद्यवर्धनित्यं गृहाण हरिवल्लभे पस्पुनिलेंడి हरिद्रञ्चमयानीतं देवी कल्याणदायिनी शोभाद्यवर्धनित्यं गृहाण हरिवल्लभे इति हरिद्रोदकस्नानं समर्पयामि कुंकुमे कुंकुमं शोभनं दिव्यं सर्वदा मङ्गलप्रदं मया नीतं महादेवी तुभ्यं दास्यामि शाम्भवीम् ॐ तत्संयोरावृणीमहे घातुं यज्ञाय घातुं यज्ञपतये देवी स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं दिगादवेशं शं नोऽस्तद्विपदे शं चतुष्पदे शं चतुष्पदे ॐ श्यां शिष्यां शिष्यां आप देना